अष्टत्रिंशः श्लोकः। मैवं स्युः मन्दभाग्यायाः क्लेशा निर्वेदहेतवः येन अनुबन्धं निर्वृत्य पुरुषः शममृच्छति इति श्लोकः समाप्तः। पूर्वम् अस्मिन् श्लोके किम् उक्तमस्ति? पिङ्गलया, अहं मन्दभाग्या नास्मि। मम भाग्यम् उत्तममस्ति, यतोहि मम क्लेशाः निर्वेदहेतवः अभवन्, येन अनुबन्धं निरुत्य पुरुषः शमं ऋच्छति। तादृशः हेतवः समभवन् इति तया उक्तं पूर्वम्। अतो हि अहं कृतकृत्यास्मि इति। अग्रिमश्लोकः। अत्र तेनोपकृतमादाय शिरसा ग्राम्यसङ्गताः त्यक्त्वा दुराशः शरणं व्रजामि तमधीश्वरम्। अत्र किं भवति? अत्र पदच्छेदनं। तेन उपकृतम् आदाय शिरसा ग्राम्यसङ्गताः त्यक्त्वा दुराशाः शरणं व्रजामि तम् अधीश्वरम्। तदानीं पिङ्गल पश्चात्तापम् अनुभवति, यतोहि तस्यां भगवतः प्रति भगवन्तं प्रति किं जातमस्ति? अत्र भक्तिरपि जाता इति किं वदति इदानीं? तेन उपकृतम् आदाय। तेन केन उपकृतम् इत्युक्ते उपकारः। भगवान् इदानीं मयि प्रसन्नः अस्ति इति कारणात् उपकृता अस्मि इदानीं। तेन उपकृतम् उपकारः अथवा मयि प्रसन्नः अस्ति। तेन उपकृतम् आदाय, तेन इत्युक्ते भगवता कृष्णेन अथवा हरिणा उपकृतम् आदाय इत्युक्ते स्वीकृत्य, शिरसा आदाय, शिरसा स्वीकृत्य, तेन किमपि उपकृतमस्ति, दत्तमस्ति, तत् मम कृते बहु लाभकारकमस्ति इति मत्वा तत् शिरसा आदाय स्वीकृत्य। शिरसा इत्युक्ते किं भवति? अत्र अर्थः, भावार्थः शिरसा आदाय नत्वा इति। उपक्रम इत्युक्ते विनयेन स्वीकृत्य ग्राम्यसङ्गताः दुराशाः त्यक्त्वा। दुराशाः त्यक्त्वा इति अस्ति पदमस्ति। दुराशा इत्युक्ते आशाः कीदृशाः भवन्ति? कीदृश्यः भवन्ति आशाः? दुराशाः, पापाशाः, पापं कारयन्ति इति तादृश्यः आशाः ताः त्यक्त्वा, कामाः ताः त्यक्त्वा पुनः कीदृशः
कामाः सन्ति ग्राम्यसङ्गताः। ग्राम्य इत्युक्ते किं भवति? ग्राम्यसङ्गतः, सङ्गतः इत्युक्ते योग्याः। ग्राम्याः, ग्राम्या आशा। ग्राम्य इत्युक्ते क्षुद्रम् इति, नीचं, नीच अथवा क्षुद्र इति अर्थः। ग्राम्याः आशाः, दुराशाः। ग्राम्यविषये, ग्राम्यविषये इत्युक्ते किं? ग्राम्यविषयः इत्युक्ते शास्त्रेषु ग्राम्यविषय इति पदं भवति। पुनः पुनः ग्राम्यविषय इत्युक्ते तत्र विषयासक्तिः, भोगासक्तिः, भगवतः विषये आसक्तिः, अनासक्तिः ग्राम्यविषये। भौतिकविषयेषु आसक्तिः भवति, ग्राम्यविषय इत्युक्ते इति उच्यते। ग्राम्यसङ्गताः, ग्राम्यविषयेषु सङ्गतिं जनयन्ति, आसक्तिं जनयन्ति तादृशः आशाः, दुराशाः, ताः त्यक्त्वा तम् अधीश्वरं शरणं व्रजामि, शरणं गच्छामि, तस्य आश्रयं प्राप्नोमि। कस्य? तम् अधीश्वरम्। अधीश्वरः केवलम् ईश्वरम् अधीश्वरः अस्ति। अधीश्वर इत्युक्ते सर्वेषाम् अधीश्वरः, प्रभुः, उत्तमोत्तमप्रभुः। अनेकाः देवताः सन्ति। अनेकाः इत्युक्ते किं? पुनः सर्वाः देवताः इत्युक्ते सर्वे देवाः, यथा यम, अग्निवर्ण इत्यादयः सन्ति, ततोपि अधिकः सः अधीश्वरः। तेषामपि अधिकः अधीश्वरः, तेषामपि नियमनं करोति सः। तादृशः कः? उत्तमोत्तमः, सर्वोत्तमः सः भगवान्। अत्र कृष्णः नारायणः तमधीश्वरं शरणं व्रजामि, तस्य आश्रयं प्राप्नोमि। भगवद्गीतायां किमुक्तमस्ति भगवता? सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं तां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। सर्वधर्मान् परित्यज्य, सर्वधर्मान् इत्युक्ते सर्वम् अन्यत् मयि एव मन आदत्स्व, मयि बुद्धिं निवेशय, निवसस्यसि मयि एव, ततो ऊर्ध्वं न संशयः। मयि एव तव भक्तिरस्तु, अनन्या भक्तिरस्तु इति तादृशं भक्तमेव अहं सर्वपापेभ्यो मोक्षयिष्यामि इति भगवतः वचनं, प्रतिज्ञा अस्ति। प्रतिजानाति सः। व्रजामि तमधीश्वरम्। प्रश्नाः सन्ति अत्र? नास्ति। अग्रे सरेम। चत्वारिंशः श्लोकः। सन्तुष्टा श्रद्धधत्तेदत् यथा लाभेन जीवति, विहरामि अमुनैव अहम् आत्मना रमणेन वै। विहराम्यमुनैव अहम् आत्मना रमणेन वै। सन्तुष्टा किमस्ति? अहं सन्तुष्टा अस्मि। अहं सन्तुष्टा अस्मि। श्रद्धधति इति, श्रद्धधति एतत् यथा लाभेन जीवति। विहरामि अमुना
एव अहम् आत्मना रमणेन वै। इदानीं स्वस्मिन् रमणम् आत्मनि एव रमणं विवृणोति सा। आत्मनि एव रमणम् इत्युक्ते आत्मसन्तुष्टा, आत्मसन्तुष्टा अथवा आत्मसन्तुष्टा यदृच्छालाभसन्तुष्टः इति भगवद्गीतोक्ति। यथा यदृच्छालाभसन्तुष्टः किं भवति? यदृच्छा किं भवति? यदृच्छा अस्य अर्थः कः? यदृच्छा यदृच्छा इत्युक्ते यत्किमपि प्राप्यते तस्मिन्नेव रमणं। लोभः नास्ति, कामः न भवति इति। यदृच्छालाभसन्तुष्टः यत् प्राप्यते तस्मिन्नेव रतिः, तस्मिन्नेव सन्तुष्टिः भवति तस्य इति यदृच्छालाभसन्तुष्टः। इदानीं सापि पिङ्गलापि तदेव अनुभवति। सन्तुष्टा श्रद्धधति इत्युक्ते श्रद्धधाना इति श्रद्धधति इति शत्रन्तपदमस्ति। श्रद्धधति एतद् यथालाभेन जीवति। श्रद्धधति इत्युक्ते श्रद्धया जीवनं करोति, श्रद्धाभावनमस्ति तस्याः मनसि। श्रद्धाभावनं कस्मिन् श्रद्धाभावनं, कस्य विषये श्रद्धाभावनं भवति? पुनः भगवतविषये विरक्तिः, भौतिकविषये श्रद्धाभावनं भवति। श्रद्धधति सा सन्तुष्टा यत्किमपि लभ्यते तस्मिन्नेव सन्तोषमनुभवति, तृप्तिमनुभवति, अधिकं न कामयते। सा यथालाभेन जीवति। लाभ इत्युक्ते प्राप्तिः। यथालाभेन यावत् प्राप्तिः भवति, यत् प्राप्यते तस्मिन्नेव लाभेन एव जीवति, तस्मिन्नेव सन्तुष्टा तथा जीवति अपि। जीवति पुनः शत्रन्तपदं जीवनं कुर्वती सा। विहरामि अमुना एव अहम् आत्मना रमणेन वै। विहरामि, विहरणं करोमि इत्युक्ते जीवनं यापयामि, जीवनयापनं करोमि, विहरामि। अधिकं तत्र अधिकः मोहः नास्ति। इदानीमद्य मया लब्धं भोजनार्थं तस्मादेव अहं सन्तुष्टा विहरामि। पुनः अग्रे किं भवति इति न जानामि, परन्तु सन्तुष्टा अस्मि, विहरामि। अमुना इत्युक्ते अमुना किम्? अमुना इत्युक्ते एतेन आचरणेन, एतद् आचरणं कुर्वती अहं विहरामि आत्मना रमणेन वै। आत्मना रमणेन वै अपि विहरामि, तत्रापि भवति। आत्मना रमणेन, आत्मना ते रमणेन। रमण इत्युक्ते सन्तुष्टिः। रमणम् इत्युक्ते किम्? आनन्दः। आत्मनि आनन्दः भवति, तेन एव अनुभवन्ती अहं विहरामि, जीवामि। So whatever I get from that, I am happy. I don't expect more, and I happen to live like this with self-satisfaction.
अग्रिमश्लोक संसारकूपे पतितं विषयैर्मुषिते क्षणं ग्रस्तं कालाहीनात्मानं कोऽन्यस्त्रातुमधीश्वरः। संसारकूपे पतितं पदानि संसारकूपे पतितं विषयैः मुषिते क्षणं ग्रस्तं कालाहिन आत्मानं कः अन्यः त्रातुम् अधीश्वरः। संसारकूपे पतितं संसारकूपे अत्र पतितम् आत्मानमिति तस्य पदस्य विशेषणमस्ति। आत्मानं पतितं संसारकूपे पतितम् आत्मानं कः अन्यः त्रातुम् अधीश्वरः समर्थः इति कः अन्यः इति प्रश्नः। संसारकूपे पतिता अस्मि अहं, तस्य कः अत्र आत्मा वै आत्मा अथवा सा पिङ्गला संसारकूपे संसारस्य कूपे संसारसागरे भवसागरे पतिता अहं। पतिता इत्युक्ते किं पतनं किं सूचयति? अधोगतिः अथवा पीडा इति। अधोगतिः संसारसागरे बद्धा अहम् अधोगतिं प्राप्ता तत्र बद्धा मुक्तिं न पश्यन्ति। पुनः विषयैः मुषिते क्षणं मुषित तथा ईक्षणम् इति पदच्छेदनं कर्तुं शक्यं। मुषित इत्युक्ते किम्? मूषित मूषक इति जानन्ति? मूषकपदस्य अर्थः मूषकपदस्य अर्थः कः? मूषक किमर्थं मूषक इत्युच्यते? तस्य मुष्णाति इति। मुष्णाति मीन्स् अपहरति अस्माकं भक्ष्यं भोज्यपदार्थानि तथा भोज्यपदार्थान् इत्यादीनि अपहरति इति मुष्णाति। इट् राब्स् मुष्णाति मूषक। सो मुषित इत्युक्ते अपहृतः ईक्षणम् इत्युक्ते दृष्टिः। ईक्षते प्रतीक्षते दृष्टि अत्र कस्य इति? ईक्षणम् इत्युक्ते दूरदृष्टिः अथवा विमर्शनशक्तिः विवेकशक्तिः विवेचनशक्तिः। इदम् उत्तमम् इदं दोषकारकम् इति विवेचनशक्तिः मुषिता अस्ति। मुषिता इत्युक्ते अपहृता अस्ति। विवेचनसामर्थ्यम् अपहृतमस्ति तैः विषयैः विषयपदार्थैः अपहृतम् अस्ति। मम बुद्धिः अपहृता अस्ति इति विषयः इत्युक्ते पुनः विषयासक्तिः। संसारकूपे पतितं विषयैः मुषिते क्षणं। मुषिते क्षणः कः? आत्मा। तादृशम् आत्मानं पुनः कीदृशम् आत्मानं? कालाहिना ग्रस्तं। कालस्य अहिना
कालनाम्ना अहिः. What is अहिः? कालसर्पः सर्पः. अहिः सर्पः. कालनामकसर्पः तेन कालनामकसर्पः तेन ग्रस्तः. ग्रस्तः इत्युक्ते बन्धितः अथवा तेन ग्रास means what? Swallow. Yeah. मुखे गृहीतः. तस्य कालाहिना मुखे गृहीतः ग्रस्तः. यथा सूर्यग्रहणसमये अपि ग्रस्तकालः भवति. सूर्यग्रस्तः, राहुग्रस्तः, केतुग्रस्तः. ग्रस्तः कालाहिना कालनामकसर्पेण अहं ग्रस्ता अस्मि. तादृशम् आत्मानं को अन्यः त्रातुम् अधीश्वरः शक्नोति इति प्रश्नः. को अन्यः त्रातुम् अधीश्वरः एव त्रातुं शक्नोति इति अर्थः. अधीश्वरेण विना अन्य कोऽपि अपि त्रातुं न शक्नोति. बिकास् एव्रिबडि एल्स्, अन्ये सर्वेपि कदाचित् किं ते सर्वे पूर्वमपि आगतमस्ति. पूर्वमपि उक्तं किं सर्वे देवाः अपि विरिञ्चि अपि सर्वेपि कालायना ग्रस्ताः एव इति. केवलम् अधीश्वरः सर्वोत्तमः एव देवः, सः एव कृष्णः एव त्रातुं शक्नोति, समर्थः इति कारणात् तमेव शरणं व्रजामि. ग्रस्तं कालायन विषये सर्वं बहुत्र आगच्छति किल. कालायन कालसर्पेण ग्रस्तः गृहीतः, परन्तु वयं जीवाः तदेव सन्तोषकारकः इति अनुभवामः. तस्य विचारः एव तस्य विचारः एव न आगच्छति मनसि. इदानीं कालः सन्निहितः, परन्तु तदेव ग्रस्तोपि अस्माकम् अनुभवे न आगच्छति. तदेव वयं आनन्दः इति अस्माकं मनसि भवति. अस्तु. आत्मैव अग्रे आत्मैव ह्यात्मना गोप्ता निर्विद्येत यदाखिलात् अप्रमत्त इदं पश्येत् ग्रस्तं कालायना जगत्. किं भवति? आत्मैव हि आत्मनः आत्मा एव हि आत्मनः गोप्ता निर्विद्येत यदा अखिलात् अप्रमत्तः इदं पश्येत् ग्रस्तं कालाहिना जगत्. तो प्रथमं किम् अस्ति वाक्यम्? आत्मैव ह्यात्मना गोप्ता. आत्मा एव आत्मनः गोप्ता. What is गोप्ता? गोप्ता गोप्तृ इति अर्थः. यथा पिता अस्ति तथा गोप्ता कर्ता. प्रोटेक्टर.
गोपयति गोपयति इति क्रियापदं भवति गोपयति रक्षति रक्षति आत्मा एव हि आत्मनः गोप्ता आत्मैव हि आत्मनो बन्धु आत्मैव रिपुरात्मनः आत्मनात्मनोद्धरेत् आत्मानमुद्धरेत् आत्मैव आत्मा एव हि आत्मनः रक्षिता रक्षकः किं स्वस्य प्रयत्नेन अथवा प्रयत्नेन एव उन्नतिः भवति स्वप्रयत्नं कर्तव्यम् अन्यथा वस्तुतः अन्य कोऽपि अस्माकं रक्षकाः न भवन्ति परमात्मानं विना रक्षकः न भवति केवलं गुरुः भवति माता भवति पिता भवति मित्राणि भवन्ति ते उपदेशं कुर्वन्ति परन्तु यावत् पर्यन्तं स्वयमेव स्वस्य एव प्रयत्नः न भवति तावत् उन्नतिः न साध्या आत्मा एव हि आत्मनः गोप्ता रक्षकः निर्विद्येत यदा अखिलात् अप्रमत्तः इदं पश्येत् हस्तं कालाहिना जगत् कः पश्येत् कः पश्येत् आत्मा पुनः आत्मा पश्येत् अप्रमत्तः इदं पश्येत् यदा यदा इति अस्ति यदा यदा इदं ग्रस्तं पश्येत् इदं ग्रस्तं पश्येत् यदा इदं ग्रस्तं पश्येत् किं पश्येत् जगत् पश्येत् यदा आत्मा इदं ग्रस्तं कालायना जगत् जगत् ग्रस्तं जगत् पश्येत् केन ग्रस्तमस्ति कालायना जगत् इदं सर्वं जगत् कालायना जगत् अस्ति केवलम् आत्मा एव न परन्तु सर्वं जगत् कालायना ग्रस्तमस्ति जगत् जगत् लोकः कालाहिना कालसर्पेण ग्रस्तं गृहीतमस्ति सर्वं जगदपि नष्टं भवति क्रमेण इदं तथ्यं सत्यं यः पश्येत् इदमेव सत्यमस्ति इदमेव तथ्यमिति सत्यमस्ति इदमेव शाश्वतं सत्यमस्ति नित्यं सत्यं तु इदमेव अस्ति इति यः जानीयात् यः जानाति अप्रमत्तः अप्रमत्त इत्युक्ते असम्मूढः असम्मूढः मत्तः मत्तः नास्ति सः अप्रमत्तः मूढः नास्ति बुद्धिं विनियुज्य विवेकयुतः यः सः इदं जगत् कालाहिना कालसर्पेण कालेन ग्रस्तमस्ति इदं यः जानाति सः आत्मनः एव रक्षकः भवति तथा अखिलात् यदा अखिलात् निर्विद्येत अखिलात् इत्युक्ते सर्वात् पदार्थात् सर्वजगतः निर्विद्येत इत्युक्ते
निर्वेदः पूर्वमपि अस्माभिः चर्चितः आसीत् निर्वेदः निर्वेदमाप्नोति निर्वेद वेद वैराग्यं किं वैराग्यं वैराग्यं निर्वेदम् आप्नोति इत्युक्ते विरक्तिम् अथवा वैराग्यम् आप्नोति अखिलात् सर्वेषु विषयेषु सर्वेषु भौतिकविषयेषु विरक्तिम् आप्नोति निर्विद्येत इति विधिलिङ्गपदमस्ति निर्वेदं प्राप्नुयात् इति तस्य विरक्तिः भवेत्. So he is like a yama niyama pranayama, yama niyama asana pranayama pratyahara. Pratyahara is like withdrawing. So withdrawing from all the worldly matters. So withdrawing from all the worldly matters. So that with that he is going to have its atmaratihi atmaneva santushtaha. Uh, 42 42 43 okay. त्रयश्चत्वारिंशः श्लोकः. श्रीब्रह्मण उवाच एवं व्यवसितमतिर्दुराशां कान्ततर्षजां चित्वा उपशममास्थाय शय्याम् उपविवेश सा. एवं व्यवसितम् अतिदुराशां कान्ततस्रजाम् अनन्तरं छित्त्वा उपशमम् आस्थाय शय्याम् उपविवेश सा. सो इदानीं सा विरमति. एतत् सर्वं गीतं किं करोति सा? ओके. एवम् इत्युक्ते किम्? एवं पूर्वं इदानीं ब्राह्मणस्य वचनं. ब्राह्मणः कः? सन्न्यासी अवधूतः. तस्य पुनः इदानीम् अवधूतस्य वचनं कस्य प्रति? कं प्रति वचनं? यदुमहाराजस्य प्रति वचनं. ब्राह्मणवाच एवं सर्वम् उक्त्वा एवं सा पिङ्गळा किं करोति? व्यवसितमतिः. व्यवसितं अवसितम् निश्चितमिति. निश्चितम् अवसितमतिः सा निश्चितमतिः. इदानीम् एतत् सर्वं ज्ञात्वा भगवान् श्रीकृष्णः एव उत्तमोत्तमः. स एव तस्याः त्राता रक्षकः अधीश्वरः. तस्मिन्नेव शरणं गन्तव्यम् इति सर्वं निश्चितमतिः सा निश्चयं कृत्वा अति व्यवसितमतिः दुराशां
दुराशां कान्ततर्षजां तर्ष इति पदमस्ति तर्ष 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 शक्ते इच्छा इच्छा काम कान्त कान्त इत्युक्ते पुनः सा तस्य पिङ्गला सा वेश्या कान्त कान्त इत्युक्ते यः मनः प्रसन्नं करोति कान्त इत्युक्ते मनः प्रसन्नं करोति सः सः कान्त अत्र पुरुषः आगच्छन्ति स्म तस्याः समीपे पूर्वं कान्तदर्शनं तेषामपि अभिलाषा आसीत् इदानीं धनस्य प्रापणार्थं धनार्जनार्थं सा कान्तदर्शजा आसीत् कान्तानाम् अभिलाषा आसीत् कान्ता इत्युक्ते पुरुषः कोऽपि सः सुन्दरपुरुषः आगच्छतु धनं ददातु इति तस्याः पूर्वं दुराशा आसीत् तादृशां दुराशां कान्ततर्षजां कान्त इच्छा कान्तानाम् इच्छा तेन अथवा इच्छा तया जातां जामिति जाताम् उद्भूतां दुराशां छित्त्वा इत्युक्ते तस्य छेदनं धारणं कृत्वा तेन मुक्तिं प्राप्त्वा उपशमम् आस्थाय उपशमम् इत्युक्ते शान्तिं विरतिम् उपरतिम् आस्थाय प्राप्य सा शय्याम् उपविवेश शय्याम् इत्युक्ते शय्यायाम् उपविष्टवती शय्यायाम् उपाविशत् so thinking all this she kantatarshaja durasha by she had this durasha before understanding all this what kind of durasha was she was having which that durasha was because of her wanting these handsome people or the people who had money. So that kind of asha etc. she chitva, she tyaktva. Finally, what? Uparatim. She got her mind calm mind, and then shayam upavesha. She got back into or sat in the bed. Means she rested. Sat in the bed means she rested. अग्रे पुनः तस्य ब्राह्मणस्य वचनम् आशा हि परमं दुःखं नैराश्यं परमं सुखं यथा संच्छिद्य कान्ताशां सुखं सुष्वापपिङ्गला आशा हि परमं दुःखं नैराश्यं परमं सुखं. So this we all know. आशा हि परमं दुःखम्. आशा हि कस्य विषये आशा पुनः भगवतः विषये भगवतः प्रति आशा भवति चेत् तत्तु हिताय भवति मोक्षाय भवति मोक्षसाधनं भवति. परन्तु इदानीं भौतिकविषये आशा भवति चेत् परमं दुःखं दुःखकारणं भवति. नैराश्यं परमं सुखम् इति निराशा आशा एव न भवेत् कस्मिंश्चित् अपि
आशा एव न भवेत् तत्येव परमं तादृशः पुरुष एव सुखेन निवसति. What is it called in Bhagavad Gita? एतादृश पुरुषः सन्यासी इति अस्ति, परन्तु he doesn't expect anything, he doesn't want anything. Sama dukkha sukha kshami. In some line it comes to sama dukkha sukha. Dukkeshu api tasya samana manasthiti bhavati. Anantaram sukeshu api samana manasthiti. Yasya asha na bhavati. One who is not expecting anything, he cannot be disappointed. Right? So he is always happy. Yatha sanchidya kantasham sukham sushvapa pingala. Sanchidya punah tasya chitva iti puramasit tadeva samchidya samyak chitva samyak tyaktva chetanam krutva kanta asham kantanam asham punah dhanika purushanam आशां कामनां त्यक्त्वा सा पिङ्गला सुखं सुष्वाप सुखं सुखेन सुष्वाप सुष्वाप इति स्वपिति पदस्य लिट्लकार रूपमस्ति स्वपिति सुष्वाप सुखेन सा निद्रां गतवती. She lied down. So what do we learn from with this was a Pingala's story was a bit long. Desires. Had to curtail our desires. Too many desires. Desires. Ashaya. This was a very good one, Mahoday. So what do you summarize this? Like, what do we learn? When the asha is not good, and nirasha means not having desire gives us good. So We need to have some desires. Otherwise we cannot function. She even gave up desire for moksham, I think. She just gave up all desires, I think. So some desire means like what kind of desire? Mahoday, Sumati, Mahoday. I mean, like not Moksha desire, Mahoday. Of course. Moksha desire should be there. Huh? But what about our this daily activities? She has nothing. She has Bhautika no desire. desires. Bhautika, okay. So we should not have desire to earn money. There is artha kama, dharma artha kama. But so without moksha, money, we need money also. Moksha is the last purushartha. Last purushartha, yeah. But moksha, yes, we should have. But other three, dharma, artha, kama. Kama is it. Then money, then what else we should have? We want money. What else we need? Sukha, bhoga, kama. So we need money, so we should desire money. And then we also desire for success. So that success is like depends on what is success for somebody. What is your definition of success?
So Mahoday, even learning Not Sanskrit, undermining someone. we have to have desire to learn Sanskrit, then only. Yeah, exactly. Yeah, that's a good thing. No, but not undermining somebody, like desires, like in professions, like people do. They put down the other people to come up. Those kind with the dharma, dharma, by practicing dharma, That is true. Yes, a desire without harming somebody else. In every field, yeah. So, but so you one is have that, to do Shamatam. You have to do some karma. Karma. Nishkama karma iti. Nishkama karma yoga. That's what Krishna says, the Bhagavad Gita. Offer everything to him. Like a Krishna Arpanam, say that, and don't think of the result. Just do as an Arpanam for him. So Nishkama karma, so we with a desire, karma kuryat, one should desire, but without entanglement or without attachment. Without a return. The return, attachment, and then without expecting return. Karmanyeva adhikaraste ma phaleshu kadachana iti. But yeah, all these are like, I mean, all these things are like nice to say, but difficult to do. To put it into practice. Yeah. Very difficult. We have to do some, it is at least to some extent. So because all these like our kama, krodhadi, arishad vargaha, so that they prevent us, right? Prevent, and they are obstacles. So when we try to do something without desire, and then let's say I try to do some work like my Jivanurti office work without desire. If something goes wrong or something happens, then that without doing, it's difficult to let it go, right? Because the ego comes. And though at the end of the day we know that this is all Nashvara and that, but in those moments it's very short-sighted, and then we hang on to those egos and other different emotions, and then pursue it. Mahodaya, a person has to have desire, but those should be good desires, not other desires. But if he fails, temporarily he can be disappointed, but he should be able to get balance within some time. Let it happen. We'll try again. Yeah. That's why they say that you have to do Sharanagati. I mean, like when you completely, you become like a child, and then God will take care of you. I mean, like a child, He will protect you, but complete Maha Vishwasam, So that we have to develop. Yeah. It's very difficult to do karma without any side effects. Right. So we all read all these things and the whole Bhagavad Gita and all this Ramayana, Mahabharata, Bhagavad. But again, while practicing, while living, so many things happen, and then we'll lose our way and get entangled to this. Sometimes I think people think they have to always succeed, but
Many times the thing that is a loss or the thing that is not to your desire, it actually is for you. Maybe something better is going to come along, or you're going to have such a big lesson from it that it becomes your best friend. Correct. So I have seen many times, like when watching or reading this success related, no, how to become a millionaire, all these kind of things, no? Or even the rich people, you might have also heard, right? People who have money, for them it is easy to say, money is not important, and there are many other much better things to do in life. Don't worry about money, it comes and goes, right? But does that really appeal to a person who doesn't have money? Because he's always fighting. No, it cannot. It cannot happen. People who have with full stomach, means they don't have hunger, they can talk of, yeah, this is not important. But people who are hungry, they know the struggle. So it becomes difficult. Like, so how one wants to take it. And also when something abhibhava means like what, the setback. When there is setback in something, sometimes we feel that this is because I failed. It's not because I was able to, and it was my choice not to do it. But in the world, the failure happens, and then many times, though it was because of our because incapability or not able to do it, we fail at it, but that hurts our ego, and then we again get back into it and try to win, show that yes, I'm a winner, not a loser. But Mahodaya, after all, our karma comes in picture, no? Whatever is to happen. Yeah. No, even though many times the word teaches us a lesson by failing us, but difficult to stop at that. How could I fail? So here what happens is like Pingala, like she has like maybe when nobody came to her, right? The customers, and or she became old. She is unable to attract people. So now she is all virakta, like that. Yeah. So like that could happen to us also with all with the setbacks, and after we lose our capacity to like we have the different madas, like what adhikara mada, yavana mada, and other than dhana mada. Okay? So when we have that, unless you practice from a younger age, you won't be able to do it when you get older. Right. That also needs some practice from young. Right. Yeah. They say the spiritual thing, awakening doesn't come just like that. Yeah. And then as long as we have dhanam, as long as we have this yavana, means the enough strength in our body, and then as long as we have adhikara, the authority or authority or that's somebody. That's what Bhajagovindam says, Yeah. It's shlokas, that's all those shlokas, Bhajagovindam. Yeah. Like when you are young, you go after all those things. Yeah. Yavat vittoparjana shaktah tavat. Yeah, exactly. But so unless we lose it, only after losing it, then we feel like hapless. Then okay, there's no other way, so let's now orient ourselves towards Bhagavan, spiritual things.
So that What a very complex issue, but one has to live with all this. right. Depends But at from least that time should to time. happen. It's a good. That's why Kunti was asking. You may klesha all the time. Yeah. Kunti was all the time she was having klesha. And she ultimately ended in klesha. इदानीम् अत्र भागवतमहापुराणे 11स्कन्धे 8मोऽध्यायः समाप्तः. 11 8th chapter is complete in Bhagavata. The 9th starts next. So there are few more shlokas. I think we should complete 9th. Few more gurus. All the 24 gurus are not over. Yeah, Naru. More like maybe I don't know how many are over. Do anybody is keeping count? Samya Bhagini is keeping. Samya Bhagini had the count. Mahoday, I have the count. I don't know if it is accurate. It's like either 16 or 17, Mahoday. Yeah. Okay, so next one, how many? I don't know. 31 shlokas are there. Next in the, oh no, Bhagavan, yeah, I think 31, 33. That is the end of, I think, but the gurus are going to end, number of gurus are going to end soon, but then again some shlokas in the 9th adhyaya. Okay, we'll continue next week. Thank you. Namaskara. Thank you. Namaskara. Dhanyavadah, Mahoday. Dhanyavadah, Mahoday. Namaskara. Namaskara.